दशकं 80 स्यमन्दक उपाख्यानं सत्राजिदस्त्वमधलुब्धवदर्कलब्धं दिव्यं स्यमन्दकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयिरतां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्रापमृगयाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कवीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसुः सत्राजिद गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गदो भूकविगुहाम् भवन्तमवितर्कयन्नदिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् विभो रघुपदे हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यथितभक्तचूडामणिः बुद्ध्वाथ तेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन् अमुमागा सपदि च सत्राजिदे मणिं प्रादा तदनु सखलु व्रीळालोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादाद् मणिं गहनाशयः व्रीळाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते हि गान्धिनेय कृतवर्मगिरा निपात्य सत्राजिदं शतधनुर्मणिमाजहार शोकात् कुरूनुपगदामवलोक्य कान्तां हत्वा द्रुतं शतधनुं समहर्षयस्तां रत्ने सशङ्ग इव मैथिलगेहमेत्य रामो गदां समशिशिक्षत धार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजिद कुचरिदस्य युयोजहिंसाम् अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूति उपदातु मिति ब्रुवन्ति भक्तस्त्वयि स्थिरधर सहि गान्धिनेयः तस्यैव कावधमदि कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुजान्दरशयः पवनेशपायाः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।